अथ सामवेदीय तलवकारशाखान्तर्गत छान्दोग्योपनिषदि पञ्चमोऽध्यायः। अथ प्रथमः खण्डः प्राणदेवता उपासना। ॐ यो ह वै ज्येष्ठं च श्रेष्ठं च वेद ज्येष्ठश्च ह वै श्रेष्ठश्च भवति प्राणो वावज्येष्ठश्च श्रेष्ठश्च यो ह वै वसिष्ठं वेद वसिष्ठो ह स्वानां भवति वाग्वाववसिष्ठः यो ह वै प्रतिष्ठां वेद प्रतिहतिष्ठति अस्मिश्च लोके अमुष्मिश्च चक्षुर्वावप्रतिष्ठा यो ह वै सम्पदं वेद सगं हस्मै कामाः पद्यन्ते दैवाश्च मानुषाश्च श्रोत्रं वावसम्पत् यो ह वा आयतनं वेद आयतनगं स्वानां भवति मनोहव आयतनम् अथः प्राणाः अहगं श्रेयसि व्युदिरे अहगं श्रेयान् अस्मि अहगं श्रेयान् अस्मि इति तेह प्राणाः प्रजापतिं पितरम् एत्य ऊचुः भगवन् कः नः श्रेष्ठः इति तान् होवाच यस्मिन् वह उत्क्रान्ते शरीरं पापिष्टतरम् इव दृश्यते सः वः श्रेष्ठः इति सा हवाक् उच्चक्राम सा संवत्सरं प्रोष्य पर्येत्य उवाच कथं चक्षुः ह उच्चक्राम तत्संवत्सरं प्रोष्य पर्येत्य उवाच कथम् अशकतर्ते मज्जीवितुम् इति यथा अन्धाः अपश्यन्तः प्राणन्तः प्राणेन वदन्तो वाचा शृण्वन्तः श्रोत्रेण ध्यायन्तो मनसा एवम् इति प्रविवेशः चक्षुः श्रोत्रगं ह उच्चक्राम तत्संवत्सरं प्रोष्य पर्येत्य उवाच कथम् अशकतर्ते मज्जीवितुम् इति यथा भदिराः अशृण्वन्तः प्राणन्तः प्राणेन वदन्तो वाचा पश्यन्तः चक्षुषा ध्यायन्तः मनसा एवम् इति प्रविवेशः श्रोत्रम् मनोह उच्चक्राम तत्संवत्सरं प्रोष्य पर्येत्य उवाच कथम् अशकतर्ते मज्जीवितुम् इति यथा बालाः अमनसः प्राणन्तः प्राणेन वदन्तो वाचा पश्यन्तः चक्षुषा शृण्वन्तः श्रोत्रेण एवम् इति प्रविवेशः मनः अथ ह प्राणः उच्चिक्रमिष्यन् सः यथा सुहयः षड्वीषः शङ्कून् संखिन्देत् एवम् इतरान् प्राणान् समखिदत् तगंह अभिसमेत्य ऊचुः भगवन् एधि त्वं नः श्रेष्ठोऽसि मा उत्क्रामीः इति अतः एनं वाक् उवाच यत् अहं वसिष्ठः अस्मि त्वं तद्वसिष्ठोऽसि इति अतः एनं चक्षुः उवाच यत् अहं प्रतिष्ठा अस्मि त्वं तत्प्रतिष्ठा असि इति अतः एनगं श्रोत्रम् उवाच यत् अहं सम्पत् अस्मि त्वं तत्सम्पत् असि इति अतः एनं मनः उवाच यत् अहम् आयतनम् अस्मि त्वं तत् आयतनम् असि इति
न वै वाचो न चक्षुगुंसि न श्रोत्राणि न वनागुंसि इति आचक्षते प्राणाः इति एवाचक्षते प्राणो हि एव एतानि सर्वाणि भवति इति पञ्चमाध्यायस्य प्रथमः खण्डः। अथ पञ्चमाध्यायस्य द्वितीयः खण्डः। मन्थरहस्यम्। सहोवाच किं मे अन्नं भविष्यति इति यत्किञ्चित् इदम् अश्वभ्यः आशकुनिभ्यः इति स ऊचुः तद्वा एतत् अनस्य अन्नमनोह वै नाम प्रत्यक्षं नः वा एवं विधि किञ्चन अनन्नं भवति इति सहोवाच किं मे वासो भविष्यति इति आपः इति ऊचुः तस्माद्वा एतत् आशिष्यन्तः पुरस्तात् उपरिष्टाच्च अद्भिः परिधदति लम्भुकोह वासो भवति अनग्नोह भवति तद्धयेतत् सत्यकामो जाबालो गोश्रुतये वैयाग्रपद्यवा योक्त्वा उवाच यद्यप्येनत् शुष्काय स्थानवे ब्रूयात् जायेरन्न एव अस्मिन् शाखाः प्ररोहेयुः पलाशानि इति। अथ यदि महज्जिगमिषेत् अमावास्यायां दीक्षित्वा पौर्णमास्यां रात्रौ सर्वौषधस्य मंथं दधि मधुनोः उपमथ्य ज्येष्ठाय श्रेष्ठाय स्वाहा इति अग्नौ आद्यस्य हुत्वा मंथे संपातम् अवनयेत् वसिष्ठाय स्वाहा इति अग्नौ आद्यस्य हुत्वा मंथे संपातम् अवनयेत् प्रतिष्ठायै स्वाहा इति अग्नौ आद्यस्य हुत्वा मंथे संपातम् अवनयेत् संपदे स्वाहा इति अग्नौ आद्यस्य हुत्वा मंथे संपातम् अवनयेत् आयतनाय स्वाहा इति अग्नौ आद्यस्य हुत्वा मंथे संपातम् अवनयेत्। अथ प्रतिसृप्याञ्जलौ मंथम् आधाय जपति अमो नामासि अमाहिते सर्वम् इदगं सह हि ज्येष्ठः श्रेष्ठः राजा अधिपतिः स माद्यैष्ट्यगं श्रैष्ट्यगं राज्यम् आधिपत्यं गमयतु अहम् एव इदगं सर्वम् असामि इति। अथ खलु एतयश्च पच्च आचामति तत्सवितुः वृणीमः इति आचामति वयं देवस्य भोजनम् इति आचामति श्रेष्ठगं सर्वधातम् अमिति आचामति तुरगं भगस्य धीमहि इति सर्वं पिबति निर्निज्यं कंसं चमसं वा पश्चात् अग्नेः संविशति चर्मणि वा स्थण्डिले वा वाचं यमो अप्रसाहः सह यदि स्त्रियं पश्येत् संवृद्धं कर्म इति विद्यात् तदेष श्लोकः यदा कर्मसु काम्येषु स्त्रियगं स्वप्नेषु पश्यति समृद्धिं तत्र जानीयात् तस्मिन् स्वप्ननिदर्शने इति पञ्चमाध्यायस्य द्वितीयः खण्डः। अथ पञ्चमाध्यायस्य तृतीयः खण्डः। पञ्चाग्निविद्या श्वेतकेतुः आरुणेयः पञ्चालानागं समितिं येयाय तगंह प्रवाहनो जैवलिः उवाच कुमारानुत्वा अशिषत् पिता इति अनुहि भगवः इति वेत्त यदितोऽधि प्रजाः प्रयन्तीति न भगवः इति
वेत्थ यथा पुनरावर्तन्त इति न भगवः इति वेत्थ पथो देवयानस्य पितृयानस्य च व्यावर्तना इति न भगवः इति वेत्थ यथासौ लोको न सम्पूर्यत इति न भगवः इति वेत्थ यथा पंचम्याम् आहुताौ आपः पुरुषवचसो भवन्ति इति न एव भगवः इति अथानु किम् अनुशिष्टो अवोचथाः यो हि मानि न विद्यात् कथगं सोऽनुशिष्टो ब्रुवीत इति सः हायंस्तः पितुः अर्धमेयाय तगुं होवाच अनुशिष्य वाव किल मा भगवान् अब्रवीत् अनुत्वा अशिशम् इति पञ्चमाराजन्यबन्धुः प्रश्नान् अप्राक्षीत् तेषां न एकञ्चन शकं विवक्तुम् इति स होवाच यथा मा त्वं तदा एतान् अवदो यथा अहं येषां न एकञ्चन वेद यदि अहम् इमान् अवेदिष्यं कथं ते न अवक्ष्यम् इति सः ह गौतमो राज्ञः अर्धमेयाय तस्मै प्राप्तायार्हाञ्चकार सः ह प्रातः सभागः उदेयाय तगुं होवाच मानुषस्य भगवान् गौतम वित्तस्य वरं वृणीथा इति स होवाच तवैव राजन्मानुषं वित्तं यामेव कुमारस्यान्ते वाचम् अभाषत तामेव मे ब्रूहीति सः कृच्छी बभूव तगं चिरं वसेति आज्ञापयाञ्चकार तगुं होवाच यथा मा त्वं गौतमा वदः यथा इयं न प्राक्त्वत्तः पुरा विद्या ब्राह्मणान् गच्छति तस्मात् उ सर्वेषु लोकेषु क्षत्रस्य एव प्रशासनम् अभूत् इति तस्मै होवाच इति पञ्चमाध्यायस्य तृतीयः खण्डः। अथ पञ्चमाध्यायस्य चतुर्थः खण्डः। असौ वावलोको गौतमाग्निः तस्य आदित्यः एव समित् रश्मयो धूमः अहः अर्चिः चन्द्रमा अङ्गाराः नक्षत्राणि विस्फुलिङ्गाः तस्मिन् अग्नौ देवाः श्रद्धां जुह्वति तस्य आहुतेः सोमो राजा संभवति इति पञ्चमाध्यायस्य चतुर्थः खण्डः। अथ पञ्चमाध्यायस्य पञ्चमः खण्डः। पर्जन्यो वाव गौतमाग्निः तस्य वायुः एव समित् अभ्रं धूमो विद्युत् अर्चिः अशनि अङ्गाराः ह्रादुनयोः विस्फुलिङ्गाः एतस्मिन् अग्नौ देवाः सोमगं राजानं जुह्वति तस्याः आहुतेः वर्षगं संभवति इति पञ्चमाध्यायस्य पञ्चमः खण्डः। अथ पञ्चमाध्यायस्य षष्ठः खण्डः। पृथिवी वाव गौतमाग्निः तस्याः संवत्सरः एव समित् आकाशो धूमः रात्रिः अर्चिः दिशो अङ्गाराः अवान्तरदिशो विस्फुलिङ्गाः तस्मिन् अग्नौ देवाः वर्षं जुह्वति तस्य आहुतेः अनग्नं संभवति इति पञ्चमाध्यायस्य षष्ठः खण्डः। अथ पञ्चमाध्यायस्य सप्तमः खण्डः। पुरुषो वाव गौतमाग्निः तस्य वाक् एव समित् प्राणो धूमः जिह्वा अर्चिः
चक्षुः अंगाराः श्रोत्रं विस्फुलिंगाः तस्मिन् अग्नौ देवाः अन्नं जुह्वति तस्याः आहुते रेतः संभवति। अथ पंचमाध्यायस्य अष्टमः खण्डः। योषावाव गौतमाग्निः तस्या उपस्थः एव समित् उपमन्त्रयते सः धूमः योनिः अर्चिः यद् अन्तः करोति ते अंगाराः अभिनन्दाः विस्फुलिंगाः तस्मिन् अग्नौ देवाः रेतो जुह्वति तस्य आहुतेः गर्भः संभवति। अथ पंचमाध्यायस्य नवमः खण्डः। इति तु पंचम्याम् आहुतौ आपः पुरुषवचसो भवन्ति इति सः उल्भावृतो गर्भो दशवा नववा मासान् अन्तः शयित्वा यावद्वा अदजायते सः जातो यावद् आयुषं जीवति तं प्रेतं दिष्टमितो अग्नयः एव हरन्ति यतः एव इतो यतः सम्भूतो भवति। इति पंचमाध्यायस्य नवमः खण्डः। अथ पंचमाध्यायस्य दशमः खण्डः। तद्य इत्थं विदुः ये च इमे अरण्ये श्रद्धा तपः इति उपासते ते अर्चिषम् अभिसंभवन्ति अर्चिषो अहनः आपूर्यमाणपक्षात् यान् षट् उदङ्गेति मासागुंस्तान् मासेभ्यः संवत्सरात् आदित्यात् चन्द्रमसो विद्युतं तत्पुरुषो अमानवः सह एनान् ब्रह्म गमयति एष देवयानः पन्था इति। अथ यः इमे ग्रामः इष्टापूर्ते दत्तम् इति उपासते ते धूमम् अभिसंभवन्ति धूमात् रात्रिगं रात्रेः अपरपक्षात् यान् षट् दक्षिणा एति मासागंस्तान् न एते संवत्सरम् अभिप्राप्नुवन्ति मासेभ्यः पितृलोकात् आकाशात् चन्द्रमसम् एष सोमो राजा तद्देवानाम् अन्नं तं देवाः भक्षयन्ति तस्मिन् यावत् सम्पातम् उषित्वा अथ एतम् एव अध्वानं पुनर्निवर्तन्ते यथा एतम् आकाशात् वायुर्भूत्वा धूमो भवति धूमो भूत्वा अभ्रं भूत्वा मेघो भवति मेघो भूत्वा प्रवर्षति ते इह व्रीहि यवा ओषधि वनस्पतयः तिलमाशा इति जायन्ते अतो वै खलु दुर्निष्प्रपतरं यो हि अन्नम् अत्ति यो रेतः सिञ्चति तद्भूयः एव भवति तद्यैह रमणीयचरणाः अभ्यासोह यत्ते रमणीयां योनिम् आपद्येरन् ब्राह्मणयोनिं वा क्षत्रिययोनिं वा वैश्ययोनिं वा अथ यः इह कपूयचरणाः अभ्यासोह यत्ते कपूयां योनिम् आपद्येरन् श्वयोनिं वा सूकरयोनिं वा चण्डालयोनिं वा अथ एतयोः पतोः न कतरेण च तानि इमानि क्षुद्राणि आस कृदावर्तीनि भूतानि भवन्ति ज्यायस्व म्रियस्व इति एतत् तृतीयगं स्थानं तेन असौ लोको न सम्पूर्यते तस्मात् जुगुप्सेत
तदेष श्लोकः। स्तेनो हिरण्यस्य सुरां पिबगंश्च गुरोस्तल्पमावसन् ब्रह्मः च एते पतन्ति चत्वारः पञ्चमश्च आचरगंस्तैः इति। अतः य एतान् एवं पञ्चाग्नीन् वेद न सह तैः अथाचरन् पाप्मना लिप्यते शुद्धः पूतः पुण्यो लोको भवति य एवं वेद य एवं वेद इति। पञ्चमाध्यायस्य दशमः खण्डः। अथ पञ्चमाध्यायस्य एकादशः खण्डः। वैश्वानर उपासना। प्राचीनशाल औपमन्यवः सत्ययज्ञः पौलिशिः इन्द्रद्युम्नो भाल्लवेयो जनः शार्कराक्ष्यः बुडिल अश्वतराशिः तेह एते महाशालाः महाश्रोत्रियाः समेत्य मीमागंसां चक्रुः को न आत्मा किं ब्रह्म इति। देह सम्पादयाञ्चक्रुः उद्दालको वै भगवन्तः अयम् आरुणिः सम्प्रतिः इमम् आत्मानं वैश्वानरम् अध्येति तगं हन्त अभ्यागच्छाम इति तगं हाभ्याजग्मुः सः सम्पादयाञ्चकार प्रक्ष्यन्ति माम् इमे महाशालाः महाश्रोत्रियाः तेभ्यो न सर्वम् इव प्रतिपत्स्ये हन्ताहं मन्यः अभ्यनुशासामि इति। तान् होवाच अश्वपतिर्वै भगवन्तः अयं कैकेयः सम्प्रतीमम् आत्मानं वैश्वानरम् अध्येति तगुं हन्ताभ्यागच्छाम इति तगुं ह अभ्याजग्मुः तेभ्योः प्राप्तेभ्यः पृथक् अर्हाणीकारयाञ्चकार साह प्रातः सञ्जिहान उवाच न मेस्तेनो जनपदे न कदर्यः न मद्यपः न अनाहिताग्निः न अविद्वान् न स्वैरी स्वैरिणी कुतो यक्ष्यमाणो वै भगवन्तः अहम् अस्मि यावत् एकैकस्मा ऋत्विजे धनं दास्यामि तावत् भगवद्भ्यो दास्यामि वसन्तु भगवन्तः इति तेह ऊचुः येन ह एव अर्धेन पुरुषश्चरेत् तगं ह एव वदेत् आत्मानम् एव इमं वैश्वानरगं सम्प्रत्यध्येषि तमेव नो ब्रूहि इति। तान् होवाच प्रातर्वः प्रतिवक्तास्मीति तेह समित्पाणयः पूर्वाह्ने प्रतिचक्रमिरे तान् ह अनुपनीय एव एतत् उवाच इति। पञ्चमाध्यायस्य एकादशः खण्डः। अथ पञ्चमाध्यायस्य द्वादशः खण्डः। औपमन्यव कं त्वम् आत्मानम् उपास्य इति दिवम् एव भगवो राजन् इति होवाच एष वै सुतेजाः आत्मा वैश्वानरः यं त्वम् आत्मानम् उपास्ये तस्मात् तव सुतं प्रसुतम् आसुतं कुले दृश्यते अत्सि अन्नं पश्यसि प्रियम् अत्ति अन्नं पश्यति प्रियं भवति अस्य ब्रह्मवर्चसं कुले यः एतम् एव आत्मानं वैश्वानरम् उपास्ते मूर्धा तु एष आत्मनः इति होवाच मूर्धा ते व्यपतिष्यते यन्मां न आगमिष्य इति। पञ्चमाध्यायस्य द्वादशः खण्डः।
अथ पञ्चमाध्यायस्य त्रयोदशः खण्डः। अथ होवाच सत्ययज्ञं पौलुषिं प्राचीनयोग्य कं त्वम् आत्मानम् उपास्ये इति आदित्यम् एव भगवो राजन् इति होवाच एष वै विश्वरूपः आत्मा वैश्वानरः यं त्वम् आत्मानम् उपास्ये तस्मात् तव बहुविश्वरूपं कुले दृश्यते प्रवृत्तः अश्वतरीरथो दासी निष्कः अत्सि अन्नं पश्यसि प्रियम् अत्ति अन्नं पश्यति प्रियं भवति अस्य ब्रह्मवर्चसं कुले यः एतम् एवम् आत्मानं वैश्वानरम् उपास्ते चक्षुः एतत् आत्मनः इति होवाच अन्धः अभविष्यः यन्मां नागमिष्य इति पञ्चमाध्यायस्य त्रयोदशः खण्डः। अथ पञ्चमाध्यायस्य चतुर्दशः खण्डः। अतः उवाच इन्द्रद्युम्नं भाल्लवेयं वैयाग्रपद्य तं त्वम् आत्मानमुपास्य इति वायुम् एव भगवो राजन् इति होवाच एष वै पृथक्वर्त्मा आत्मा वैश्वानरो यं त्वम् आत्मानम् उपास्ये तस्मात् त्वां पृथक् बलय आयन्ति पृथक् रथश्रेणयो अनुयन्ति अत्सि अन्नं पश्यसि प्रियम् अत्ति अन्नं पश्यति प्रियं भवति अस्य ब्रह्मवर्चसं कुले यः एतम् एवम् आत्मानं वैश्वानरम् उपास्ते प्राणः तु एष आत्मनः इति होवाच प्राणस्तः उदक्रमिष्यत् यन्मां न आगमिष्य इति पञ्चमाध्यायस्य चतुर्दशः खण्डः। अथ पञ्चमाध्यायस्य पञ्चदशः खण्डः। अथ होवाच जनकं शार्कराक्ष्य तं त्वम् आत्मानम् उपास्य इति आकाशम् एव भगवो राजन् इति होवाच एष वै बहुल आत्मा वैश्वानरो यः त्वम् आत्मानम् उपास्ये तस्मात् त्वं बहुलोऽसि प्रजया च धनेन च अत्स्यन्नं पश्यसि प्रियम् अत्ति अन्नं पश्यति प्रियं भवति अस्य ब्रह्मवर्चसं कुले यः एतम् एवम् आत्मानं वैश्वानरम् उपास्ते सन्देहस्त्वेष आत्मनः इति होवाच सन्देहस्ते व्यसीर्यते यन्मां न आगमिष्य इति पञ्चमाध्यायस्य पञ्चदशः खण्डः। अथ पञ्चमाध्यायस्य षोडशः खण्डः। अथ होवाच बुडिलम् अश्वितराश्विं वैयाग्रपद्य तं त्वम् आत्मानम् उपास्य इति आपः एव भगवो राजन् इति होवाच एष वै रयिः आत्मा वैश्वानरः यं त्वम् आत्मानम् उपास्ये तस्मात् त्वगं रयिमान् पुष्टिमान् असि अत्स्यन्नं पश्यसि प्रियम् अत्ति अन्नं पश्यति प्रियं भवति अस्य ब्रह्मवर्चसं कुले यः एतम् एवम् आत्मानं वैश्वानरम् उपास्ते वस्तिस्त्वेष आत्मनः इति होवाच वस्तिस्ते व्यभेत्स्यते यन्मां न आगमिष्य इति पञ्चमाध्यायस्य षोडशः खण्डः। अथ पञ्चमाध्यायस्य सप्तदशः खण्डः। अथः उवाच उद्दालकम् आरुणिं गौतमः तं त्वम् आत्मानम् उपास्य इति पृथिवीम् एव भगवो राजन् इति होवाच एष वै प्रतिष्ठा
आत्मा वैश्वानरः यं त्वम् आत्मानम् उपास्ये तस्मात् त्वं प्रतिष्ठितोऽसि प्रजया च पशुभिश्च अत्स्यन्नं पश्यसि प्रियम् अत्ति अन्नं पश्यति प्रियं भवति अस्य ब्रह्मवर्चसं कुले यः एतम् एवम् आत्मानं वैश्वानरम् उपास्ते पादौ तु एतौ आत्मनः इति होवाच पादौ ते व्यम्लास्ये तां यन्मां न आगमिष्यः इति पञ्चमाध्यायस्य सप्तदशः खण्डः। अथ पञ्चमाध्यायस्य अष्टादशः खण्डः। तान् होवाच एते वै खलु यूयं पृथक् इव एमम् आत्मानं वैश्वानरं विद्वागंसो अन्नम् अत्थ यस्तु एतम् एवं प्रादेशमात्रम् अभिविमानम् आत्मानं वैश्वानरम् उपास्ते सः सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मसु अन्नम् अत्ति तस्य वा एतस्य आत्मनो वैश्वानरस्य मूर्धा एव सुतेजाः चक्षुः विश्वरूपः प्राणः पृथक् वर्त्मा आत्मा सन्देहो बहुलः वस्तिः एव रयिः पृथिवी एव पादौ उरः एव वेदिः लोमानि बर्हिः हृदयं गार्हपत्यः मनः अन्वाहार्यपचनः आस्यम् आवहनीयः इति पञ्चमाध्यायस्य अष्टादशः खण्डः। अथ पञ्चमाध्यायस्य एकोनविंशः खण्डः। तत् भक्तं प्रथमम् आगच्छेत् तत्होमीयगं स यां प्रथमाम् आहुतिं जुह्यात् तां जुह्यात् प्राणाय स्वाहा इति प्राणः तृप्यते प्राणे तृप्यते चक्षुस्तृप्यते चक्षुषि तृप्यते आदित्यः तृप्यते आदित्ये तृप्यते द्यौः तृप्यते दिवि तृप्यन्त्यां यत्किञ्च द्यौश्च आदित्यश्च अधितिष्ठतः तत् तृप्यते तस्यानुतृप्तिं तृप्यते प्रजया पशुभिः अन्नाद्येन तेजसा ब्रह्मवर्चसेन इति पञ्चमाध्यायस्य एकोनविंशः खण्डः। अथ पञ्चमाध्यायस्य विंशः खण्डः। अथ यां द्वितीयां जुहुयात् तां जुहुयात् व्यानाय स्वाहा इति व्यानः तृप्यते व्याने तृप्यते श्रोत्रं तृप्यते श्रोत्रे तृप्यते चन्द्रमाः तृप्यते चन्द्रमसि तृप्यते दिशः तृप्यन्ते दिक्षु तृप्यन्तेषु यत्किञ्च दिशश्च चन्द्रमाश्च अधितिष्ठन्ति तत्तृप्यते तस्यानुतृप्तिं तृप्यते प्रजया पशुभिः अन्नाद्येन तेजसा ब्रह्मवर्चसेन इति पञ्चमाध्यायस्य विंशः खण्डः। अथ पञ्चमाध्यायस्य एकविंशः खण्डः। अथ यां तृतीयां जुहुयात् तां जुहुयात् अपानाय स्वाहा इति अपानः तृप्यते अपाने तृप्यते वाक् तृप्यते वाचि तृप्यन्त्याम् अग्निः तृप्यते अग्नौ तृप्यते पृथिवी तृप्यते पृथिव्यां तृप्यन्त्याम् यत्किञ्च पृथिवी च अग्निश्च अधितिष्ठतः तत्तृप्यते तस्यानुतृप्तिं तृप्यते प्रजया पशुभिः
अन्नाद्येन तेजसा ब्रह्मवर्चसेन इति पञ्चमाध्यायस्य एकविंशः खण्डः। अथ पञ्चमाध्यायस्य द्वाविंशः खण्डः। अथ यां चतुर्थीं जुहुयात् तां जुहुयात् समानाय स्वाहा इति समानः तृप्यते समाने तृप्यते मनः तृप्यते मनसि तृप्यते पर्जन्यस्तृप्यते पर्जन्ये तृप्यते विद्युत् तृप्यते विद्युते तृप्यन्त्याम् यत्किंच विद्युश्च पर्जन्यश्च अधितिष्ठतः तत्तृप्यते तस्य अनुतृप्तिं तृप्यते प्रजया पशुभिः अन्नाद्येन तेजसा ब्रह्मवर्चसेन इति पञ्चमाध्यायस्य द्वाविंशः खण्डः। अथ पञ्चमाध्यायस्य त्रयोविंशः खण्डः। अथ यां पञ्चमीं जुहुयात् तां जुहुयात् उदानाय स्वाहा इति उदानः तृप्यते उदाने तृप्यते त्वक् तृप्यते त्वचि तृप्यन्त्यां वायुः तृप्यते वायौ तृप्यते आकाशः तृप्यते आकाशे तृप्यते यत्किंच वायुश्च आकाशश्च अधितिष्ठतः तत्तृप्यते तस्यानुतृप्तिं तृप्यते प्रजया पशुभिः अन्नाद्येन तेजसा ब्रह्मवर्चसेन इति पञ्चमाध्यायस्य त्रयोविंशः खण्डः। अथ पञ्चमाध्यायस्य चतुर्विंशः खण्डः। सह यः इदम् अविद्वान् अग्निहोत्रं जुहोति यथा अंगारान् अपोह्य भस्मनि जुहुयात् तादृक् तत् स्यात्। अथ यः एतत् एवं विद्वान् अग्निहोत्रं जुहोति तस्य सर्वेषु लोकेषु सर्वेषु भूतेषु सर्वेषु आत्मसु हुतं भवति। तद्यत् इशिकातूलम् अग्नौ प्रोतं प्रदूयेत एवगं अस्य सर्वे पाप्मानः प्रदूयन्ते। यः एतत् एवं विद्वान् अग्निहोत्रं जुहोति तस्मात् उह एवं वित् यद्यपि चण्डालाय उच्छिष्टं प्रयच्छेत् आत्मनिह एव अस्य तद्धद्वैश्वानरे हुतगं स्यात् इति तदेष श्लोकः। यथा इह क्षुधिता बाला मातरं पर्युपासते एवगं सर्वाणि भूतानि अग्निहोत्रम् उपासत इति अग्निहोत्रम् उपासत इति पञ्चमाध्यायस्य चतुर्विंशः खण्डः। इति पञ्चमोऽध्यायः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्।